हरिः ओम नमः सर्वेभ्यः। मम संस्कृतकक्षायां सर्वेषां स्वागतम्। सर्वप्रथमम् अहं मम परिचयं वदामि। एतदस्ति मम एकं लघुभावचित्रम्। अधश्च लिखितं वर्तते मम सम्पूर्णं नाम मधुकरः शिवशङ्करः आटोळे इति। अहं महाराष्ट्रप्रान्तस्य बुलढाना जनपदतः अस्मि। अधश्च लिखितं वर्तते मम अनुसङ्केतः नाम ईमेल् ID इत्यादिकं madhukara@कक्षाकौमुदी.com इति। तर्हि अयं मम परिचयः। इदानीम् अहम् अद्य किं पाठयामि पश्यन्तु। अहं कक्षा षष्ठीतः द्वादशं पाठम् इदानीम् अहं पाठयामि। द्वादशपाठस्य नाम वर्तते दशमः त्वम् असि इति। अयं पाठः रुचिरा इति पाठ्यपुस्तकात् स्वीकृतः वर्तते। यथा वयं सर्वे जानीमः यत् रुचिरा इति NCERT द्वारा निर्मितं पुस्तकं वर्तते, तस्मात् अयं पाठः स्वीकृतः वर्तते। तर्हि इदानीं वयम् अस्माकम् अस्य पाठस्य आरम्भं कुर्मः। साक्षात् पाठस्य आरम्भात् पूर्वम् अहं कानिचन प्रश्नान् प्रष्टुम् इच्छामि। एतत् चित्रं पश्यन्तु। एतत् एकं मुखं वर्तते। कस्य मुखं वर्तते? कस्यचित् मनुष्यस्य एतत् मुखं वर्तते। परन्तु अयं मनुष्यः कीदृशः वर्तते? अस्य मुखे के भावाः सन्ति? अयं मनुष्यः दुःखी वर्तते। मनुष्यस्य दुःखस्य किं कारणं? केन कारणेन मनुष्यः दुःखी भवति? कोऽपि जानाति वा? सर्वे जानन्ति। यथा नष्टं धनं भवति चेत् मनुष्यः दुःखी भवति। कदाचित् कस्यचित् प्रियजनस्य मृत्युः भवति चेत् तेनापि मनुष्यः दुःखी भवति। नो चेत् कस्यचित् रोगस्य प्रादुर्भावेण अपि मनुष्यः दुःखी भवति। अपमानः भवति चेत् दुःखी भवति। परस्य सुखेनापि मनुष्यः कदाचित् दुःखी भवितुं शक्नोति। यतोहि यदि कश्चन दुर्जनमनुष्यः अस्ति चेत् परस्य सुखं द्रष्टुं न शक्नोति। परस्य सुखं नाम कस्यचित् अन्यमनुष्यस्य सुखं दुर्जनमनुष्यः द्रष्टुं न शक्नोति, तेन स दुःखी भवति। अस्य विपरीतमपि अस्मिन् संसारे द्रष्टुं शक्यते, तद् नाम परस्य दुःखं। यदि कश्चन सज्जनमनुष्यः अस्ति चेत् परस्य दुःखं दृष्ट्वा अयं दुःखी अपि भवति। तर्हि एवं कारणं कोऽपि भवतु, मनुष्यः बहुवारं दुःखी भवति। यदा मनुष्यः दुःखी भवति तदनन्तरं सः किं करोति? दुःखी मनुष्यः प्रायशः किं करोति? वयं सर्वे जानीमः, दुःखी मनुष्यः रोदिति। इतोपि किं किं करोति? प्रश्नस्य उत्तरं वक्तव्यं। कदाचित् मनुष्यः ईश्वरं प्रार्थयति, कदाचित् च ईश्वरं दूषयति अपि। ईश्वरं प्रार्थयन्तः अपि जनाः सन्ति, ईश्वरं दूषयन्तः अपि जनाः सन्ति। द्विप्रकारमपि। परन्तु इदानीम् अहं किम् अत्र वदामि, किं च अत्र स्थापयामि, तद् बहु महत्त्वपूर्णं वर्तते। पश्यन्तु, दुःखस्य किमपि कारणं नास्ति। दुःखं नैव करणीयं, यतोहि विश्वे कोऽपि दुःखी नास्ति। किमर्थं नास्ति? वयं सर्वे जानीमः। ईश्वरः अत्र अस्ति, ईश्वरः तत्र अस्ति, ईश्वरः तत्र अस्ति, ईश्वरः सर्वत्र अस्ति, ईश्वरः कुत्र नास्ति। अतः ईश्वरः अस्मासु एव अस्ति, अतः दुःखं न करणीयं। यदि वयं तत् ईश्वरतत्त्वं यदि जानीमः तर्हि अस्माकं दुःखस्य नाशः भवति। परन्तु तत्र एकं रहस्यं वर्तते। तद् रहस्यम् अहम् एकया कथया अत्र स्थापयामि। सा कथा एव अस्माकं पाठः अस्ति। अस्माकं पाठस्य नाम दशमः त्वम् असि इति। एनं पाठं कोऽपि जनः पाठः इति न वदतु, मा वदतु भोः। किमर्थं? यतोहि एषः पाठः बहु उत्तमा एका लघुकथा वर्तते। तर्हि एनं पाठं कथां वदन्तु। अत्रापि एतद् दृष्ट्वा मम मनसि एकम् अल्पं दुःखं वर्तते। दशमः त्वम् असि इति पाठः दशमः किमर्थं नास्ति भोः? यतोहि अस्य पाठस्य नाम्नि दशमः इति शब्दः वर्तते। तथापि अयं द्वादशः पाठः भवतु। नाम दशमः पाठः दशमस्त्वम् असि इति यदि भवति चेत् तत् वरं भवेत्। अस्तु, नाम द्वादशः पाठः दशमस्त्वमसि। वयं सर्वे जानीमः कक्षा षष्ठी रुचिरा इति पाठ्यपुस्तकम्। आगच्छन्तु, पाठस्य आरम्भं कुर्मः। सर्वप्रथमं वयं किं कुर्मः? सर्वप्रथमं वयं कुर्मः पाठस्य पठनम्। इदानीं पाठस्य पठनं किमर्थं करणीयं? तेन अस्माकम् उच्चारणशुद्धता भवति। कस्य वाक्यस्य कथं पठनं करणीयं तद् ज्ञायते। वाक्यानां प्रवाहः कथं भवति तद् अपि ज्ञायते। तथैव च
अहं शिक्षकः अहं पाठस्य पठनं करोमि, भवन्तः छात्राः अस्य पाठस्य श्रवणं करिष्यन्ति, तेन भवतां श्रवणकौशलम् अपि वर्धिष्यते। अतः पाठस्य पठनं बहु महत्त्वपूर्णं वर्तते। आगच्छन्तु पाठस्य पठनं कुर्मः। अहं साक्षात् पाठस्य पठनं करोमि, अनन्तरं च तस्य स्पष्टीकरणं करोमि। अयम् अस्माकं पाठः। एकदा 10 बालकाः स्नानाय नदीम् अगच्छन्। ते नदीजले चिरं स्नानम् अकुर्वन्। ततः ते तीर्त्वा पारं गताः। तदा तेषां नायकः अपृच्छत्, अपि सर्वे बालकाः नदीमुत्तीर्णाः? तदा कश्चित् बालकः अगणयत्, 1 2 3 4 5 6 7 8 9 इति। सः स्वं न अगणयत्। अतः स अवदत्, 9 एव सन्ति, 10मः न अस्ति। अपरः अपि बालकः पुनः अन्यान् बालकान् अगणयत्। तदा अपि 9 एव आसन्। अतः ते निश्चयम् अकुर्वन् यत् 10मः नद्यां मग्नः। ते दुःखिताः तूष्णीम् अतिष्ठन्। तदा कश्चित् पथिकः तत्र आगच्छत्। स तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्, बालकाः, युष्माकं दुःखस्य कारणं किम्? बालकानां नायकः अकथयत्, वयं 10 बालकाः स्नातुमागताः, इदानीं 9 एव स्मः, एकः नद्यां मग्नः इति। पथिकः तान् अगणयत्। तत्र 10 बालकाः एव आसन्। स नायकमादिशत्, त्वं बालकान् गणय। स तु 9 बालकान् एव अगणयत्। तदा पथिकः अवदत्, 10मः त्वम् असि इति। तच्छ्रुत्वा प्रहृष्टाः भूत्वा सर्वे गृहम् अगच्छन्। एवं मया पाठः पठितः। इदानीम् अहं पाठस्य स्पष्टीकरणं करोमि। अर्थात् अस्माकं पाठ्ये यानि कानि वाक्यानि सन्ति तेषां सर्वेषां वाक्यानाम् अहं स्पष्टीकरोमि। इदानीं भवन्तः सर्वे छात्राः हस्ते लेखनीं स्वीकृत्य उपविशन्तु, सिद्धाः भवन्तु। अहं यत् यत् अत्र कथयामि, तत्र यत् यत् महत्त्वपूर्णं वर्तते तत्तत् सर्वं भवद्भिः लेखनीयं च। इदानीम् अहं कानिचन शब्दानां केषाञ्चन शब्दानाम् अर्थं स्पष्टीकरोमि, कुत्रचित् व्याकरणस्य विवेचनं करोमि, कुत्रचित् समानार्थी शब्दान् अपि पाठयामि। तानि सर्वाणि तत्र यत् यत् भवतां कृते महत्त्वपूर्णं वर्तते तत् सर्वं लिखन्तु। अस्तु, इदानीं वयं पाठस्य आरम्भं कुर्मः। पश्यन्तु, अयमस्ति अस्माकं पाठस्य प्रथमः परिच्छेदः। एकदा 10 बालकाः स्नानाय नदीम् अगच्छन्। एकदा अर्थात् कस्मिंश्चित् समये, कदाचित् 10 बालकाः। 10 बालकाः अर्थात् वयं सर्वे गणनां जानीमः, 1 तः 10 पर्यन्तं। ते सर्वे 10 बालकाः अगच्छन्। कुत्र अगच्छन्? नदीम् अगच्छन्। किमर्थं? स्नानाय नदीम् अगच्छन्। पश्यन्तु, स्नानाय नदीम् अगच्छन्। स्नानाय स्नानं कर्तुं वयं प्रतिदिनं स्नानं कुर्मः। प्रातः उत्थाय वयं सर्वप्रथमं शौचादिकं कृत्वा स्नानं कुर्मः। प्रतिदिनं गृहे स्नानं कुर्मः। परन्तु एकवारम् एते बालकाः किं चिन्तितवन्तः? नदीं गच्छामः, नदी मध्ये जलक्रीडां कुर्मः, तत्रैव जलक्रीडया तत्र स्नानमपि भवेत्। अतः एते बालकाः स्नानं कर्तुम् अगच्छन्। कुत्र अगच्छन्? नदीम् अगच्छन्। अग्रे पश्यन्तु, अग्रिमं वाक्यं, ते नदीजले चिरं स्नानम् अकुर्वन्। अत्र पश्यन्तु, ते अर्थात् के? ते बालकाः। अत्र ते इति सर्वनामपदं बालक इति पदाय प्रयुक्तं वर्तते। अर्थात् ते बालकाः। ते बालकाः नदीजले, नदीजले अर्थात् नद्याः जले। वयं सर्वे जानीमः, नदी मध्ये जलं भवति, जलं प्रवहति नदी मध्ये। तस्मिन् प्रवहति जले चिरं स्नानम् अकुर्वन्। चिरम् इति शब्दस्य कः अर्थः? चिरं नाम बहुकालपर्यन्तं, बहु समयं यावत्, यथेच्छं यावत्पर्यन्तं तृप्तिर्न भवति तावत्पर्यन्तं ते बालकाः स्नानम् अकुर्वन्। वयं सर्वे जानीमः, बालकाः चञ्चलाः भवन्ति, तेभ्यः क्रीडा बहु रोचते, अतः जलक्रीडा तु इतोपि अधिकं रोचते।
अतः बालकाः चिरं स्नानम् अकुर्वन् बहुकालपर्यन्तं स्नानं कृतवन्तः। यथेच्छं स्नानम् अभवत्, तदनन्तरं ते किं कुर्वन्ति, ततः ते तीर्त्वा पारं गताः। ततः अर्थात् तदनन्तरं, कस्मादनन्तरं, चिरं स्नानात् अनन्तरं ते अर्थात् ते बालकाः तीर्त्वा अर्थात् तरणं कृत्वा, नदीजले तरणं वयं जानीमः, एवमेवं तरणं कुर्वन्ति बालकाः, तीर्त्वा पारं गताः नाम एकस्मात् तटात् अपरं तटं प्रति तरणं कृत्वा ते बालकाः पारं गताः, नद्याः पारं, द्वितीयं तीरं प्रति सर्वे बालकाः गताः। कथं गताः? जलतरणं कृत्वा गताः। सर्वे बालकाः इदानीं नद्याः अपरं तटं प्रति आगताः सन्ति। तदा अर्थात् तस्मिन् समये तेषां नायकः, तेषां नायकः, तेषाम् अर्थात् केषां? तेषां बालकानां नायकः अपृच्छत्। नायकः नाम किं? मुख्यः। वयं सर्वे जानीमः, कुत्रापि गच्छन्तु बालकानां कश्चन लघुगणोऽपि स्यात्, तत्र तेषु बालकेषु कश्चन बलवान् बुद्धिमान् बालकः नायकः भवति। तर्हि स नायकः अपृच्छत् स प्रश्नं करोति। किं प्रश्नं करोति पश्यन्तु। अपि सर्वे बालकाः नदीम् उत्तीर्णाः? किं सर्वे बालकाः नदीं तीर्त्वा अत्र आगताः वा इति स प्रश्नं करोति। अर्थात् वयं सर्वे अत्र आगतवन्तः, कश्चन बालकः पृष्ठतः एव अस्ति वा न वा इति स प्रश्नं करोति। अर्थात् सर्वे बालकाः अत्र आगताः वा इति तस्य प्रश्नः। यदा स नायकः प्रश्नं करोति तदा अर्थात् तस्मिन् समये कश्चित् बालकः अगणयत्। अर्थात् कश्चन बालकः नायकस्य वाक्यं श्रुत्वा गणनां करोति। किं गणनां करोति सः? वयं सर्वे गणनां जानीमः। 1 2 3 4 5 6 7 8 9 इति। परन्तु अत्र पश्यन्तु, अत्र किं भवति, अत्र बहु महत्त्वपूर्णम् एकम् अत्र वाक्यं वर्तते। सः स्वं न अगणयत्। एतद् वाक्यं ध्यानेन पश्यन्तु। सः अर्थात् कः? सः बालकः, एषः बालकः, सः यः गणनां करोति सः बालकः। सः किं करोति? स्व अर्थात् आत्मानं न अगणयत्। अर्थात् स बालकः अन्यान् सर्वान् बालकान् गणयति, परन्तु आत्मानं न अगणयति, स्वं न अगणयति। तेन कारणेन तत्र बालकाः कति आसन्? 10 बालकाः। स स्वं परित्यज्य, आत्मानं परित्यज्य अन्यान् बालकान् गणयति। अर्थात् अतः सः अवदत् 9 एव सन्ति। अतः स गणनकर्ता बालकः वदति अत्र 9 एव बालकाः सन्ति, दशमः नास्ति। दशमः अर्थात् दशमः बालकः नास्ति इति। इदानीं सर्वे शङ्किताः जाताः, अरे वयं तु 10 बालकाः स्मः, इदानीं 9 एव किमर्थम्? अतः अपरः अपि बालकः, अपरः नाम द्वितीयः कश्चन, अपरः अपि बालकः पुनः अर्थात् पुनरेकवारम् अन्यान् बालकान् अगणयत्। अत्र एषः अपि बालकः अन्यान् बालकान् गणयति। अन्यान् अर्थात् स्वं परित्यज्य अन्ये बालकाः सन्ति, तान् एव गणयति, आत्मानं न गणयति। तस्य परिणामस्तु स एव। तदा अर्थात् तदानीं तस्मिन् समये अपि 9 एव बालकाः आसन्। बालकानां संख्या का जाता? 9 एव जाता। इदानीम् अत्र किं किं जातं तत्सर्वम् अहं चित्रद्वारा अत्र स्पष्टीकरोमि। पश्यन्तु, अत्र कति बालकाः सन्ति? 10 बालकाः सन्ति। वयम् अत्र गणनां कुर्मः। 1 2 3 4 5 6 7 8 9 10 इति 10 बालकाः सन्ति। परन्तु इदानीम् एषः बालकः गणनां करोति। 1 2 3 4 5 6 7 8 9। इदानीं सः 9 बालकान् तु गणयति, आत्मानं न गणयति। अतः एषः बालकः वदति 9 एव सन्ति, अयि भो 9 बालकाः एव सन्ति, दशमः कुत्र इति स चिन्तयति। तदनन्तरं पुनः अपरः बालकः गणयति। 1 2 3 4 5 6 7 8 9। एषः बालकः अपि अन्यान् सर्वान् गणयति,
परन्तु आत्मानं न गणयति, अतः एषः अपि दुःखितः भवति। वदति 9 एव बालकाः सन्ति, 10मः बालकः कुत्र अस्ति इति सर्वेषां मनसि चिन्ता जाता। अतः अर्थात तेन कारणेन ते निश्चयम् अकुर्वन्, तैः निश्चयः कृतः। कः निश्चयः कृतः? यत् 10मः नद्यां मग्नः। 10मः नाम किं? 10मः बालकः नद्यां मग्नः। नद्यां मग्नः, नदी मध्ये मग्नः। मग्नः तत्र नद्याः जले निमज्य मृतः इति। तेन कारणेन ते दुःखिताः, ते सर्वे बालकाः दुःखिताः जाताः। तूष्णीम् अतिष्ठन् इति। तूष्णीम् अतिष्ठन् अर्थात् शान्ततया उपविष्टाः। दुःखिताः यतोहि ते तु 10 बालकाः आसन्, इदानीं 9 एव सन्ति। एकः बालकः कदाचित् नदी मध्ये निमज्य मृतः, अतः ते दुःखं कृतवन्तः। तथा च तूष्णीम् अतिष्ठन्, शान्ततया उपविष्टाः सर्वे बालकाः। तदनन्तरं किं भवति? तदा कश्चित् पथिकः तत्र आगच्छत्। तदा अर्थात् तस्मिन् समये कश्चित् पथिकः नाम किं? पथिकः अर्थात् सर्वप्रथमं पथ इति शब्दस्य अर्थं वदन्तु। पथ नाम मार्गः। पथिक अर्थात् मार्गेण यः गमनं करोति स पथिकः, अर्थात् यात्री। यात्रां करोति, अस्मात् ग्रामात् तत्र गच्छति, तस्मात् ग्रामात् तत्र गच्छति, एवं यात्रां कुर्वाणः कश्चन पथिकः। तदा कश्चित् पथिकः तत्र आगच्छत्। एवम् अयमस्ति अस्माकं पथिकः, अयं तत्र आगतः। तदा सः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्। इदानीम् अहं किञ्चित् व्याकरणविवेचनं करोमि। सः अर्थात् कः? सः इति सर्वनामपदम् अत्र कस्मै प्रयुक्तं वर्तते? भवन्तः सर्वे जानन्ति, अहं पाठितवान् अस्मि। सः पथिकः, अत्र सः इति सर्वनामपदं पथिकाय प्रयुक्तं वर्तते। सः पथिकः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्। इदानीं तान् बालकान् दृष्ट्वा, अत्र बालकान् इति विशेष्यपदं वर्तते, दुःखितान् इति च विशेषणं। बालकान्, कीदृशान् बालकान्? दुःखितान् बालकान्। तान् इति सर्वनामपदं वर्तते, बालकानामेव। तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्। अर्थात् स पथिकस्तत्र आगच्छति, सर्वे बालकाः तत्र दुःखिताः सन्ति, तूष्णीम् उपविष्टाः सन्ति। तान् दृष्ट्वा अयं पथिकः पृच्छति, भो बालकाः, पश्यन्तु अत्र बालकाः इति सम्बोधनरूपं वर्तते, सम्बोधनबहुवचनं। बालकाः, युष्माकं दुःखस्य कारणं किम्? अर्थात् युष्माकं दुःखस्य किं कारणं? किमर्थं भवन्तः सर्वे दुःखिताः सन्ति? तदा अग्रे किं भवति? बालकानां नायकः अहम् उक्तवान् यत् बालकेषु कश्चन एकः नायकः भवति एव। स बालकानां नायकः। पश्यन्तु, अयमस्ति दुःखी वराकः नायकः। स नायकः वदति, वयं 10 बालकाः स्नातुम् आगताः, अर्थात् वयमत्र 10 बालकाः स्नानं कर्तुम् आगताः स्मः। इदानीं 9 एव स्मः। इदानीम् अर्थात् अस्मिन् समये 9 एव स्मः। अत्र इदानीं शब्दस्य अहं समानार्थी शब्दान् वक्तुम् इच्छामि। इदानीम् अस्य समानार्थी शब्दः वर्तते अधुना, साम्प्रतं, सम्प्रति इत्येते अस्य इदानीम् इति शब्दस्य समानार्थिनः शब्दाः सन्ति। इदानीं 9 एव स्मः। इदानीम् अस्मिन् समये वयं 9 बालकाः एव स्मः। अस्य कः अर्थः? एकः नद्यां मग्नः इति, अर्थात् अस्मासु कश्चन एकः बालकः नद्यां मग्नः, नदीमध्ये निमज्य मृतः इति अस्माकं दुःखस्य कारणमस्ति। एवम् अनेन कारणेन वयम् अत्र दुःखं कुर्वाणः स्मः। तथा अग्रे किं भवति? अग्रे पथिकस्तु अधुना तेषां दुःखस्य कारणं ज्ञातवान्। तदा पथिकः गणनां करोति। पश्यन्तु, पथिकः तान् अगणयत्। अत्र पुनरेकवारम् अहं व्याकरणम् अत्र पाठयामि। पथिकः इति वाक्यस्य कर्तृपदं वर्तते। अगणयत् इति क्रियापदं वयं सर्वे जानीमः, लङ् लकारः अस्ति इति। पथिकः अगणयत्। पथिकः कान् अगणयत्? पथिकः तान् अगणयत्। तान् इति सर्वनामपदं।
कस्मै प्रयुक्तं वर्तते? तान् इति सर्वनामपदं बालकानां क्षम्यतां बालकेभ्यः प्रयुक्तम्। अर्थात् पथिकः तान् बालकान् अगणयत्। तदानीं तु तत्र तु 10 बालकाः एव आसन्। तत्र कति बालकाः आसन्? 10 बालकाः एव आसन्। सः तदा एषः पथिकः ज्ञातवान् एते बालकाः किमर्थं दुःखिताः। तस्य पथिकः अनुमानं करोति यत् एते सर्वे च बालकाः आत्मानं त्यक्त्वा अन्यान् बालकान् एव गणयन्ति, स्वं न गणयन्ति, अतः एते दुःखं कुर्वन्ति। तदा सः अर्थात् सः पथिकः नायकम् आदेशं कृतवान्। तस्य तं नायकं प्रेरितवान्, त्वं बालकान् गणयति। अर्थात् सः नायकं वदति, भो नायक, त्वम् इदानीम् एतेषां बालकानां गणनां कुरु इति सः पथिकः वदति। परन्तु सः तु 9 एव बालकान् अगणयत्। इदानीम् अत्र सः कः? सः नायकः। इदानीं सः इति सर्वनामपदं नायकाय। सः तु 9 बालकान् एव अगणयत्। पुनः यथा ते पूर्वं गणनां कृतवन्तः तथैव इदानीमपि सः करोति। सः तु 9 बालकान् एव अगणयत्। तस्य गणनामध्ये 9 बालकाः एव आसन्। तदा पथिकः अवदत्, 10मः त्वम् असि इति। इदानीं पश्यन्तु किं जातम् अत्र। तदहं चित्रद्वारा स्पष्टीकरोमि। पश्यन्तु, अयमस्ति नायकः। अयं नायकः अन्यान् सर्वान् बालकान् गणयति, परन्तु आत्मानं न गणयति। अतः अयं वदति 9 एव सन्ति, 9 एव बालकाः सन्ति। तदा तत्र एकः कश्चन पथिकः आगच्छति। स पथिकः किं वदति नायकाय, हे नायक, त्वं सर्वान् बालकान् गणय। नायकः वदति 9 बालकाः एव सन्ति। तदा अयं पथिकः वदति 10मः त्वम् असि इति। एतत् बहु महत्त्वपूर्णं वाक्यं। किं जातम् अत्र? अयं नायकः अन्यान् सर्वान् गणयति, परन्तु आत्मानं न गणयति। तदा एषः पथिकः आगत्य नायकम् आदिशति, त्वमन्यान् गणय। तदनन्तरम् एषः वदति 10मः त्वम् असि। अर्थात् एते सर्वे 9, 10मः त्वम् इति। एवम् अनेन प्रकारेण सर्वे बालकाः इदानीम् आनन्दिताः भवन्ति, यतोहि तेषां 10मः बालकः पुनः प्राप्तः वर्तते। तत् श्रुत्वा प्रहृष्टाः भूत्वा, तत् श्रुत्वा अर्थात् तत् श्रवणं कृत्वा प्रहृष्टाः आनन्दिताः। अस्य समानार्थी शब्दं पश्यन्तु, आनन्दिताः। परीक्षामध्ये कदाचित् अयं प्रश्नः स्यात्। प्रहृष्टाः इति शब्दस्य समानार्थी शब्दः कः? आनन्दिताः। विरुद्धार्थी शब्दः कः? दुःखिताः इति। पश्यन्तु, दुःखिताः, प्रहृष्टाः, आनन्दिताः, एतेषां शब्दानां ज्ञानं भवेत्। तच्छ्रुत्वा प्रहृष्टाः भूत्वा सर्वे गृहम् अगच्छन्। अर्थात् सर्वे बालकाः आनन्देन स्वस्वगृहं प्रति गतवन्तः। एवम् अनेन प्रकारेण अस्माकं पाठस्य स्पष्टीकरणं समाप्तम्। इदानीं पाठस्य आशयः कः? अर्थात् अयं पाठः भवतां पाठ्यपुस्तके अस्ति, परन्तु अयं पाठः किं बोधयति तत् महत्त्वपूर्णं वर्तते। तत् बहु महत्त्वपूर्णं वर्तते। तस्य विषये इदानीं वयं चर्चां कुर्मः। पश्यन्तु, अयं नायकः, अयम् अस्माकमेव प्रतिनिधिः। नाम अयं मनुष्यः एतेषां सर्वेषां गणनां करोति। एते सर्वे किम्? एते सर्वे अस्माकं सांसारिकाः सन्ति। नाम वयम् अस्माकं गृहस्य चिन्तां कुर्मः, अस्माकं धनस्य चिन्तां कुर्मः, वयम् अस्माकं शरीरस्य चिन्तनं कुर्मः, मित्राणां चिन्तनं कुर्मः, सामाजिकप्रतिष्ठायाः चिन्तनं, बहु किमपि वयं चिन्तनं कुर्मः। तेषां चिन्तनेन अस्माकं दुःखं भवति। वयम् अन्येषां सर्वेषां चिन्तनं कुर्मः, परन्तु स्वविषये वयं किं जानीमः? अस्माकं स्वम्, अस्माकम् आत्मानम् अयं पथिकः नाम सद्गुरुः। अयं गुरुः अस्मान् बोधयति, अस्माकम् आत्मज्ञानं कारयति। तेन अस्माकं दुःखस्य नाशः भवति इति अस्माकं पाठस्य आशयः वर्तते। अस्माकम् आत्मज्ञानेन
अस्माकं दुःखस्य अपि नाशः भवति। तर्हि एवमनेन प्रकारेण अस्माभिः पाठः पठितः। इदानीं समयो वर्तते गृहकार्यस्य। वस्तुतः अस्माकं पाठ्यपुस्तकस्य अन्तः नाम पाठस्य अधः बहवः प्रश्नाः सन्ति। तेषां प्रश्नानाम् उत्तराणि अहम् अन्यत्र कुत्रचित् स्थापयामि, परन्तु इदानीम् एनं पाठम् आधृत्य मया स्वबुद्ध्या केचन प्रश्नाः अत्र लिखिताः सन्ति। एतान् प्रश्नान् पठन्तु, एतेषु अत्र चिन्तनं कुर्वन्तु। चिन्तनं कृत्वा एकपदेन एव एतेषाम् उत्तराणि लेखनीयानि सन्ति। तानि उत्तराणि लिखन्तु, मां च प्रेषयन्तु। अहं तानि उत्तराणि परिशील्य पुनः भवतां कृते उपलब्धं कारयामि। तर्हि इदानीम् अहम् आशासे यत् अयं पाठः भवद्भिः सर्वैः सम्यक्तया पठितः। धन्यवादः।